महिम्नः पारन्ते परम विदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथा वाचः सर्वस्वमति परिणामावधि गृणन् ममाप्येष स्तोत्रे हर निरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयो रतद्व्यावृत्यायञ्च कितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविध गुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवत् तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथन पुण्येन भवता पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तव ईश्वर्यं यत्तज्जगदुदय रक्षा प्रलयकृत् त्रयी वस्तु व्यस्तन्ति सृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयाम रमणिम् विहन्तुं व्याक्रोशिं विदधतैके जडधियः किमीह किं कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादानैति च अतर्क्यैश्वर्ये त्वय्यनवसरदुस्थो हतधियः उतर्कोऽयं कांश्चिन्मुखरयति मोहाय जगतः अजन्मानो लोकाः किमवयवन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद्भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवर संशेरतै मे त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्यादृजुकुटिलनापथजुषान् नृणामेको गम्यस्त्वमसि पयसामर्णवैव महोक्षखट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेत्ति यत्तव वरदतन्त्रोपकरणम् सुरास्तान्तां वृद्धिं ददति तु भवद्भ्रूप्रणिहितान् न हि स्वात्मा रामौ विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदम् परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्ते प्रेतस्मिन् पुरमथनतैर्विस्मितैव स्तुवन् जिह्रेमि त्वां न खलु ननु दृष्टा मुखरता तव ऐश्वर्यं यत्नाद्यदुपरि विरिञ्चिर्हरिरधः परिच्छेत्तुं यात्ता वनलमनलस्कन्दवपुषः ततो भक्तिश्रद्धा भरगुरुगृणध्याङ्गिरिशय स्वयन्तस्थेताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरन् दशास्यो यद्बाहून भृतरणकण्डूपरवशान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते त्रिपुरहर विस्फूजितमिदम् अमुष्यत्वत्सेवासमधिगतसारं भुजवनम् बलात्कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्यापाताले प्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो मुह्यति खलः यद्रुद्धिं सुत्राणो वरद परमोच्चैरपि सतीम् अधश्चक्रे बाणः परिजनविधेयस्ति भुवनः
तच्चित्रं तस्मिन् वरिवसि तरि त्वच्चरणयोर् न कस्याप्युन्नत्यै भवति शिरसस्त्वयि अवनतिः अकाण्ड ब्रह्माण्ड क्षयचकित देवासुरकृपा विधेयस्यासीद्यस्ति नयन विषं संवृतवतः सकल्माशकण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गौ व्यसनिनः असिद्धार्थानैव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यै जगति जैनो यस्य विशिखाः स पश्यन्नीशत्वाविकरसुरसाधारणमभूत् स्मरस्मर्तव्यात्मा न हि वशिशुपथ्यः परिभवः महीपादाघातात् व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्यद्भुज परिगरुग्णग्रहगणम् मुहुर्दौर्दौस्थैयात्यनिभृतजटा ताडिततटा जगद्रक्षायै त्वन्नटसि ननु वामैव विभुता वियद्व्यापी तारागणगुणितफेनोद्गमरुचि प्रवाहो वाराय कृशतलघुदृष्टशिरसिते जगद्वीपाकारै जलधिवलयन्तेन कृतमेत् यनेनैवोन्नेयन् धृतमहिमदिव्यं तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिः शरैति दिधक्षोस्ते को